ओम शांति शांति शांति। सहस्रशीर्ष पुरुषः सहस्राक्ष सहस्रपाद सभेमिं विश्वतो कृत्वा अत्यधिस्तत्तजाङ्गुलं पुरुष एवेदकं सर्वं यत्भूतं यच्च भव्यं भूतां धृतस्य येषाणः यदन्नेनादिरोहति एतावानंश महिमा अदो यायं च पुरुषः पादोश्च विश्वभूतानि त्रिपादशां त्रिपाद उत्तपदे पुरुषः पादो शेखात्मबाहुणः ततो विश्वं व्यक्रामद् शासनात् असुनेमि तस्मात् विराडयायः राजो आदिपुरुषः स जातो चरित्रः पश्चात् पूर्णदोपरः यत्पुरुषेण हविषाः देवा यक्षमतन्मतः पसन्दो अशातीराज्यं ग्रीष्म इत्मशरदभि सप्ताशासन् वर्धेः त्रिसप्तशमदकृताः देवा यज्ञन्नानाः अपत्नन् पुरुषं वजं तं यक्तं बर्हिष प्रोक्तन् पुरुषज्जातमग्रह येन देवा अजयन्नः शात्या ऋषिहत्य तस्मात् यक्षा सर्वोः ऋषसम्मानि शक्रिये सन्दाकिंसि रक्ते तस्मात् यशस्तस्मानि जानः तस्मादश्व अजायन्त ये गेशोपयादः काभोग जक्षिरे तस्मात् जाता अजामयः